जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः, 15तमः श्लोकः। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थञ्च अन्तिके च तत्। ओम्। गीताचार्यः श्रीकृष्णपरमात्मा अर्जुनसमेतम् अस्मान् सर्वान् क्षेत्रक्षेत्रज्ञविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, कर्मबन्धनात् यदा आत्मा पञ्चभूतात्मकशरीरे वसति तदा आत्मा पञ्चभूते भवति। यदा कर्मबन्धस्य अन्तः भवति तदा आत्मा पञ्चभूतेभ्यः बहिः भवति। अर्थात् यदा मुक्तिं प्राप्नोति तदा आत्मा कर्मबन्धयुक्तशरीरात् बहिः स्वेच्छया शरीरं स्वीकृत्य अन्तः बहिः वा भवति। आत्मनः स्वरूपं स्वभावं तु शरीरस्य अन्तः बहिः वा भवितुम् एव भवति। यदा आत्मा शरीरे भवति तदा शरीरसञ्चरणद्वारा आत्मा अपि सञ्चरति। एवं यदा आत्मा शरीरेषु भवति ये न सञ्चरन्ति तदा आत्मा अपि न सञ्चरति। परन्तु आत्मा शरीरं विना अपि सञ्चरितुं शक्नोति। आत्मा सूक्ष्मरूपम् अणुप्रमाणं भवति। अतिसूक्ष्मो भवन्नपि सर्वव्यापी सर्वज्ञगुणत्वसहितं भवति। अतिसूक्ष्मत्वात् कोऽपि ज्ञातुं न शक्नोति। ये सामान्यजनाः 7 श्लोकात् 12 श्लोकपर्यन्तं मया उक्तान् गुणान् वर्धयितुं साधनां न कुर्वन्ति तेभ्यः आत्मज्ञानम् अतिदूरं भवति। परन्तु ये साधकाः मयोक्तान् गुणान् प्राप्तुं प्रयत्नं कुर्वन्ति तेभ्यः आत्मा समीपस्थं स्पष्टं च दृश्यते। अर्जुन, एवं श्रीकृष्णपरमात्मा अस्मान् सर्वान् आत्मनः सहजस्वरूपं स्वभावं च वर्णयति। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः वयं सर्वे श्रीकृष्णपरमात्मना शिक्षितान् गुणान् वर्धयितुं तथा आत्मनः निजज्ञानं प्राप्तुं प्रयत्नं कुर्वन्तः भवामः। अस्माकं जीवनं सार्थकं कर्तुं श्रीमन्नारायणे एव शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयम् दूरस्थञ्च अन्तिके च तत्। श्रीमद्भगवद्गीतायाः सारांशः, 8 प्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, ये तेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति।
श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा तपः यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थञ्च अन्तिके च तत्। ओम। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थञ्च अन्तिके च तत्।